श्रीआञ्जनेय सहस्रनाम स्तोत्रम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम वरानने। ॐ हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो अनघो अजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोक विनाशनः। शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेश पिङ्गरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणः प्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिः विश्वाकारश्च विश्वपः। विश्वात्मा विश्वासेव्योध विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः। प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वम् तत्त्वगम्यः सुखो ह्यजः। अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवस्वर्महर्लोको जनलोकस्तपोव्ययः। सत्यमोङ्कारगम्यश्च प्रणवो व्यापको बलः शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः। गोष्पदीकृतवाराशिः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः। जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णसत्त्वः पीतवासाः दिवाकरसमप्रभः। द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः। बुभुक्ता रहता राती गर्भः पर्वतभेदनः हेतुमा प्रांसुबीजं च विश्वभर्ता जगद्गुरुः। जगत्राता जगन्नाथो जगदीशो जनेश्वरः। जगत्पिता हरिश्रीशो गरुडन्मयभञ्जनः। पार्धध्वजो वायुपुत्रो मित्रपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्ट एव च। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदा शिवः। सन्नतिः सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रश्रीप्रदः शिवः। उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः। लङ्कारिः कालपुरुषो लङ्केशे गृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः। श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः। विश्वभोक्ता च वारीघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः। समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशो जितरोधश्च रामभक्तिविधायकः। ध्याता ध्येयो सभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः। विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः। लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः। कपिलः कपीशः पुण्यराशिद्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्येयो हृषीकेशो विष्णुभक्तो जटीबली। देवानि दर्पहा होता कर्ता हर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः। निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः। हनुमांश्च दुराराध्य सप्तसाध्यो अमरेश्वरः। जानकी घनशोकोद्धत्तापहर्ता परात्परः। वाङ्मयः सदसद्रूपकारणम् प्रकृतेः परः। भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः। पुच्छबद्धो यातु धानो यातु दानरिपुप्रियः। छायापहारी भूतेशो लोकेशः सद्गतिप्रदः। प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः। क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः। भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः। अग्निर्विभावसुर्भास्वान् यमो निर्वृतिरेव च। वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः। रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः। राहुः केतुः मरुधोता धाता हर्ता समीरकः। मशकीकृतदेवारिः दैत्यारिर्मधुसूदनः। कामः कपिः कामपालः कपिलो विश्वजीवनः। भागीरथीपदाम्बोजः सेतुबन्धविशारदः। स्वाहा स्वधा हविः कव्यम् हव्यकव्यप्रकाशकः। स्वप्रकाशो महावीरो लघुश्चामितविक्रमः। प्रडीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः। जगदात्मा जगद्योनिः जगदन्तो ह्यनन्तकः। विपाप्मा निष्कलङ्कश्च महा महदहं कृतिः। खं वायुः पृथिवी आपो वह्निर्दिक्काल एव च। क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः। हिरण्मयः पुराणश्च खेचरो भूचरो मनुः। हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः। वेदान्तवेद्योद्गीधश्च वेदवेदाङ्गपारगः। प्रतिग्रामस्थितः सद्यस्फूर्तिदाता गुणाकरः। नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः। चिन्तामणिः गुणनिधिः प्रजापतिरनुत्तमः। पुण्यश्लोकः पुरारातिः ज्योतिष्मान् शार्भरीपतिः। किलिकिल्यारवत्रस्थभूतप्रेतपिशाचकः। ऋणत्रयहरः सूक्ष्मस्थूलः सर्वगतः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः। स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारः कपीश्वरः नादरूपः परब्रह्मा ब्रह्म ब्रह्मा पुरातनः। एकोनैको जन्म शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः। तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहदृशाः। बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्सपः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहद्गलः। बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः। बृहच्छक्तिर्बृहद्वाञ्च फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः। देवाचार्य सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः। उत्तराशास्थितः श्रीदो दिव्यौषधवशः खगः शाखामृगः कपीन्द्रश्च पुराणश्रुतिसञ्चरः। चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः। पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः। मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः। शुद्धो बद्धो नित्यमुक्तो युक्ताकारो जयप्रदः प्रलयोमितमायाश्च मायातीतो विमत्सरः। मायानिर्जितदक्षश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो माया निर्वञ्चक सुखः। सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरभः कलिपावनः। रसो रसज्ञः सम्मानः तपश्चक्षुश्च भैरवः घ्राणो गन्धः स्पर्शनं च स्पर्शोऽहङ्कार मानदः। नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो। दुर्वासाः कविरङ्गिराः। भृगुर्वसिष्ठः च्यवनस्तुम्बुरुर्नारदोमलः। विश्वक्षेत्रम् विश्वबीजम् विश्वनेत्रश्च विश्वपः। याजको याजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमातेन्द्रा मन्त्रो मन्त्रयुतस्वरः। राजेन्द्रो भूपतिः कण्ठमाली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः। गणपः कीशपो भ्राता पिता माता च मारुतिः। सहस्रशीर्ष पुरुषः सहस्राक्ष सहस्रपात्। कामाजित् कामदहनः कामः काम्यफलप्रदः। मुद्राहारी च दक्षोघ्नः क्षितिभारहरो बलः। नखदंष्ट्रायुधो विष्णुभक्तो भयवरप्रदः। दर्पः दर्पदो दृप्त शतमूर्तिः अमूर्तिमान्। महानिधिर्महाभागो महाभोगो महाद्ददः। महाकारो महायोगी महातेज महाद्युतिः। महाकर्मा महानादो महामन्त्रो महामतिः। महाशयो महोदारो महादेवात्मको विभुः। रुद्रकर्म क्रूरकर्म रत्ननाभः कृतागमः। अम्बोधिलङ्घनः सिंहो नित्यो धर्मप्रमोदनः। जितामित्रो जयः सामो विजयो वायुवाहनः। जीवदाता सहस्रांशुः मुकुन्दो भूरिदक्षिणः। सिद्धार्थः सिद्धिदः सिद्धसङ्कल्पसिद्धिहेतुकः। सप्तपातालभरणः सप्तर्षिगणवन्दितः। सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः। सप्ताङ्गराज्यसुखदः सप्तमातृ निषेवितः। सप्तलोकैकमकुटः सप्तहोता स्वदाश्रयः। सप्तच्छन्दो निधिः सप्तच्छन्द सप्तजनाशयः। सप्तसामोपगीतश्च सप्तपातालसंश्रयः। मेधावी कीर्तिदः शोकहारी दौर्भाग्यनाशनः। सर्ववश्च करो भर्गो दोषघ्नः पुत्रपौत्रदः। प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखघ्नो बन्धमोक्षदः। नवद्वारपुराधारो नवद्वारनिकेतनः। नरनारायणस्तुत्यो नरनाथो महेश्वरः। मेखली कवचे खड्गी। भ्राजिष्णुर्विष्णुसारथिः। बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचग्रहघातुकः। बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः। शतमन्युस्तुतस्तुत्यः स्तुतिस्तोता महाबलः समग्रगणशाली च व्यग्रो रक्षो विनाशकः। रक्षोघ्नहस्तो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो बोद्धा तत्त्वविद्या विशारदः। अमोघो अमोघवृद्धिश्च इष्टदो अनिष्टनाशकः अर्धो अर्धापहारी च समर्थो रामसेवकः। अर्धीधन्यः सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः। अचलोद्धारको नित्यसेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिः शमः। वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरः। नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रमो जगतां पतिः। जगन्नाथः कपिश्रेष्ठः सर्ववासः सदाश्रयः सुग्रीवादिस्तुतः शान्तः सर्वकर्मप्लवङ्गमः। नखदारितरक्षश्च नखायुधविशारदः कुशलः सुधनः शेषो वासुकिस्तक्षकस्वरः। स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः। किल्यारावहताराति गर्भः पर्वतभेदनः वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः। नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः। शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः सुस्वस्थोष्टास्यः दुःखशमनः पवनात्मजः। पावनः पवनः कान्तो भक्तागः सहनो बलः मेघनादरिपुर्मेघनाद। संहृतराक्षसः। क्षरोक्षरो विनीतात्मा वानरेशः सतां गतिः। श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः। अस्थूलस्त्वननुः भर्गो देवः संहृतिनाशनः। अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधीः। अकल्मषः सत्यहेतुः सत्यगः सत्यगोचरः। सत्यगर्भः सत्यरूपः सत्यम् सत्यपराक्रमः। अञ्जना प्राणलिङ्गश्च वायुवंशोद्भवः सुधीः। भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत्। मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः। क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृत विक्रमः। कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः। लम्बोष्ठः कुण्डली चित्रवाली योगविदाम्बरः। विपश्चित्कविरानन्दविग्रहो अनन्यशासनः। फल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः। योगवेद्यो योगरक्तो योगयो निर्दिगम्बरः। अकारादिक्षकारान्त वर्णनिर्मित विग्रहः। उलूखलमुखः सिंहः संस्तुतः परमेश्वरः। श्लिष्टजङ्घश्लिष्टजानुः श्लिष्टपाणिः शिखाधरः। सुशर्मामितशर्मा च नारायणपरायणः। जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुस्थाणुरेव च। हरिरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः। गुणप्रवाहसूत्रात्मा वीतरागस्तुतिप्रियः। नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत्। अनाकुलो भवोपायो नपायो वेदपारगः। अक्षरः पुरुषो लोकनाथो रक्षः प्रभुर्दृढः। अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्ठुतः। श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः। पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वजः। योगिनी वृन्दवन्द्यश्च शत्रुघ्नो अनन्तविक्रमः। ब्रह्मचारी इन्द्रियरिपुः धृतदण्डो दशात्मकः। अप्रपञ्चः सदाचारः शूरसेन विदारकः। वृद्धप्रमोदश्चानन्दः सप्तजिह्वापतिर्धरः। नवद्वारपुराधारः प्रत्यग्रः सामगायकः। षट्चक्रधामा स्वर्लोको भयहृन्मानदो मदः। सर्ववश्यकरः शक्तिर्नेता च अनन्तमङ्गलः। अष्टमूर्तिधरो नेता विरूपस्वरसुन्दरः। धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः। लोहाङ्गः सर्वविद्धम्बी षट्कलः सर्व ईश्वरः फलभुक्कल्पहस्तश्च सर्वकर्मफलप्रदः। धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोद्धतः पञ्चविंशतितत्त्वज्ञस्तारकब्रह्मतत्परः। त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान् निर्गलः शूली माली गर्भो निशाचरः। रक्ताम्बरधरो रक्तो रक्तमालाविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा। जयो जयपरीवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतौघभञ्जनः। सद्यो जातः कामगतिः ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः। चतुर्नवतिमन्त्रज्ञः पौलस्य बलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रियः ईडितः। स्मृतिर्बीजम् सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभू दुर्गा च कामदृक्। सदा गतिर्मातरिस्वा रामपादाब्ज षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत्। रामदूतो लोकबन्धुः अन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः। रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशः प्रियसारथिः। लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः। समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीरामपाद सेवा दुरन्धरः। समस्तलोकसाक्षी च समस्तसुरवन्दितः सीता समेत श्रीरामपाद सेवा दुरन्धरः। श्री आञ्जनेय सहस्रनामस्तोत्रम् सम्पूर्णम्।